ओम वैश्वानरो न ऊत्या प्रजातु परावतः अग्निरुक्षेण वाहसा ऋतावानं वैश्वानरभृतस्य ज्योतिषस्पतिम् अजस्रं घर्मवीमहे वैश्वानरस्य तमोसनाभ्यो बृहदरिणादेकस्वपस्य या कपिः उभा पितरा महयन्न जायताग्निर्द्या वा पृथिवी भूरिरेतसा पृष्ठो दिवि पृष्ठो अग्निः पृथिव्यां पृष्ठो विश्वा ओषधीरा विवेश वैश्वानरः सहसा पृष्ठो अग्निः स नो दिवासरिषः पातु रक्तम् विज्ञोतिषा बृहता भाद्यग्निराविर्विश्वानि कृणुते महित्वा प्रादेवीर्मायाः सहते दुरेवाशिषीते शृङ्गे रक्षसे विनिक्षे उत स्वानासो दिविषन् पृथ्वे स्तिग्वायुधा रक्षसे हन्तवाऊ मदेचिदस्य प्ररुदन्ति भामानवरन्ते परिबाधो अदेवीः प्रजापतिरकामयेत प्रजासृजेजेति सतपोतप्यत स सर्पानसृजतस कामयत प्रजासृजेजेति सद्वितीयमतप्यत समयागुस्य सृजतसो कामयत हर हर महादेव हर प्रजापतिरकामयेत प्रजासृजेजेति सतपोतप्यत स सर्पानसृजतसो कामयत प्रजासृजेजेति सद्वितीयमतप्यत समयागुस्य सृजतसो कामयत प्रजासृजेजेति सतृतीयमतप्यत स एतन्दीक्षितवादपश्यत्तमवदत्ततो वै स प्रजा असृजत गत्तपस्तप्त्वा दीक्षितवात् वादं वदति प्रजा एव तद्यजमानसृजते यद्वै दीक्षितो मेध्यं पश्यत्यपात्मा दीक्षाक्रामति नीलमस्य हरोग्येत्यबद्धं मनो दरिद्रं चक्षुः सूर्यो ज्योतिषाश्रेष्ठो दीक्षे नास्माद्दीक्षापक्रामति नीलन्नरोग्येति यद्वै दीक्षितमभिवर्षति दिव्या आपोषान्ता ऊजो बलं दीक्षान्तपोऽस्य निर्भङ्ग्यं दतीर्बलं धत्तौजो धत्तबलं धत्तमामे दीक्षान् मातपो निर्वधिष्ठेत्याैतदेव सर्वमात्मन् धत्तेनास्यौजो बलं न दीक्षान्नतपो निर्भङ्ग्यग्निर्वै दीक्षितस्य देवतासोऽस्मादेतर्हि तिर इव जर्हि याति तमीश्वरको रक्षाकोऽसि हन्तो भद्रादभिश्रेणप्रेहि बृहस्पतिः प्र एताते अस्विद्या ब्रह्म वै देवानां बृहस्पतिस्तमेवान्वारभते स एनमो सम्पारयत्येदमकन्मदेव यजनं पृथिव्यात्याह देव यचनगुह्येष पृथिव्या आगच्छति यो यजते विश्वे देवा यदजुषन्तपूर्वैत्याह विश्वे ह्येतद्देवा जोषयन्ते यद्ब्राह्मणार्क्सामाभ्यां यजुषा सन्तरन्तैत्याहर्क्सामाभ्या गुह्येषु यजुषा सन्तरति यो यजते राजस्पोषेण सविषामदेवेत्याह शिशमेवैतामाशास्ते देशते गायत्रो भागैति मे सोमाय ब्रूता देशते त्रैष्टुभो जागतो भागैति मे सोमाय ब्रूता छन्दो माननु साम्राज्यं गच्छेति मे सोमाय ब्रूताद्यो वै सोमको राजानको साम्राज्यं लोकं गमजित्वा क्रीडाति गच्छति स्वानाको साम्राज्यं छन्दागोऽसि खलु वै सोमस्य राज्ञः साम्राज्यो लोकः पुरस्तात् सोमस्य क्रयादेवमभिमन्त्रयेत साम्राज्यमेव एनं लोकं गमजित्वा क्रीडाति गच्छति स्वानाको साम्राज्यं यो वैतानूनप्त्रस्य प्रतिष्ठां वेद प्रत्येव तिष्ठति ब्रह्मवादिनो वदन्ति न प्राश्न्यन्ति न जुह्वत्यथत्वतानूनप्त्रं प्रतिष्ठतीति प्रजापतौ मनसीति ब्रूजात्रिणवजिघ्रेत् प्रजापतौ त्वा मनसि जुहोमीत्येषा वैतानूनप्त्रस्य प्रतिष्ठाय एवं वेद प्रत्येव तिष्ठति यः वा अध्वर्योः प्रतिष्ठां वेद प्रत्येव तिष्ठति यतो मन्ये तानभिक्रम्य होष्यामीति तत्तिष्ठन्नाश्रावये देशा वा अध्वर्योः प्रतिष्ठाय एवं वेद प्रत्येव तिष्ठति यदभिक्रम्य जुहुयात् प्रतिष्ठाया इयात् तस्मात् समानत् प्रतिष्ठता होतव्यं
प्रतिष्ठित्येयो वा अध्वर्यो स्वं वेद स्ववानेव भवति श्रुत्वा अस्य स्वं वायव्यमस्य स्वं चमसोऽस्य स्वं यद्वायव्यं वा चमसं वारण्वारभ्याश्रावयेत् स्वादिजात् तस्मादन्वारभ्याश्राव्यस्वादेव नैति यो वै सोम अप्रतिष्ठाप्य स्तोत्रमुपाकरोत्यप्रतिष्ठितस्तोमो भवत्यप्रतिष्ठितस्तोमो प्रतिष्ठितान्युक्तान्यप्रतिष्ठितो यजमानो प्रतिष्ठितोद्भर्युर्वायव्यं वै सोमस्य प्रतिष्ठा च वसोऽस्य प्रतिष्ठा सोमस्तोमस्य स्तोम उत्थानां ग्रहं वा गृहीत्वा च वसम्पूर्णीय स्तोत्रमुपाकुर्यात् प्रत्येव सोमग्स्थापयति प्रतिस्तोमं प्रत्युत्थानि प्रतियजमानस्तिष्ठति प्रत्यध्वर्युः यज्ञं वा एतत् सम्भरन्ति यत्सोमक्रयण्यै पतञ्जज्ञमुखमोहविर्धाने यर्हिषविर्धाने प्राची प्रवर्तये जिस्तरे तेनाक्षमुपाञ्ज्याद्यज्ञमुख एव यज्ञमनुसन्तनोति प्राञ्चवग्निं प्रहरन्त्यत्पत्नी मानयन्त्यन्वनागोऽसि प्रवर्तयन्त्यथवा अस्यैषधिष्ठियो हीयते सोऽनुध्यायति स ईश्वरो रुद्रो भूत्वा प्रजां पशून् यजमानस्य शमयितोर्यर्हि पशुमाप्रीतमुदञ्चन्नयन्ति तर्हि तस्य वशश्रपणो हरेत्तेनैवैनं भागिनं करोति यजमानो वा आहवनिञ्जो यजमानं वा एतत् विकर्षन्ते यदाहवनिञ्जात्पशुश्रपणो हरन्ति स वै वस्यान्निर्मन्थ्यं वा कुर्यात् यजमानस्य सात्मत्वाय यदि पशोरवदानन्नश्येदाज्यस्य प्रत्याख्याय भवत्येत्सैव ततः प्रायश्चित्र्ये पशुं विवत्सुरीरणयस्तान् कामयेतार्तिमार्च्छेजुरिति कुविदङ्गेति नमो वृत्तिपत्यर्थाद्भ्ये दुहुयान्नमो वृत्तिमेवैषां वृन्देता जगार्तिमार्च्छन्ति प्रजापतेर्जायमाना प्रजा जाताश्च या इमाः तस्मै प्रतिप्रवेदय जगित्वागो अनुमन्यताम् इमं पशुं पशुपते ते अद्य बध्नां यज्ञे सुकृतस्य मध्ये अनुमन्यस्व सुयजायजामजिष्टं देवानामिदमस्तु हव्यं प्रजानन्तः प्रतिगृह्णन्ति पूर्वे प्राणमङ्गेभ्यः पर्याचरन्तं सुवर्गं याहि पथिभिर्देवयानैरोषधीषु प्रतिष्ठा शरीरैः येषामीशे पशुपतिः पशूनां चतुष्पदामुत च द्विपदां निष्क्रीतोऽयं यज्ञिजं भागमे दुरायस्पोषायजमानस्य सन्तु ये बध्यमानमनुबध्यमाना अभ्यैक्षन्तमनसा चक्षुषा च अग्निस्तागो अग्रे प्रमुमोक्तदेवः प्रजापतिः प्रजया संविधानः य आरण्याः पशवो विश्वरूपा विरूपाः सन्तो बहुधैकरूपाः वायुस्तागो अग्रे प्रमुमोक्तदेवः प्रजापतिः प्रजया संविधानः प्रमुञ्चमाना भुवनस्य रेतो गातुं धत्त यजमानाय देवाः उपाकृतकोशशवानं यदस्थाज्जीवन् देवानामप्येतु पाथः नाना प्राणो यजमानस्य पशुना यज्ञो देवेभिः सह देवयानः जीवन् देवानामप्येतु पाथः सत्यास्तु यजमानस्य कामाः यत्पशुर्मायुपकृतोरो वा पद्भिराहते अग्निर्मा तस्मादेन सो विश्वान्मुञ्चत्वगोहसः शिपिकार उपेतन यज्ञं देवेभिरन्वितम् पाशात् पशुं प्रमुञ्चनबन्धाद्यज्ञपतिं परि अदितिः पाशं प्रमुमोक्त्वेदन्नमः पशुभ्यः पशुपतये करोमि अरातीयन्तमधरं कृणोमि यन्विश्वस्तस्मिन् प्रतिमुञ्चामि पाशं त्वामुदेदधिरे हव्यवाहको श्रुतं कर्तारमुतयज्ञियं च अग्ने सलक्षः सतनुर्हि भूत्पाथः व्याजातवेदो जुषस्व जातवेदोपपया गच्छदेवान् त्वमो हि होता प्रथमो